श्रीगुरुभ्यो नमः। हरिः ओम्। अथ अथर्ववेदस्य रोहिणी वनस्पतिः सूक्तम्। ॐ रोहण्यशिरोहण्यस्नच्छिन्नस्य रोहाणि रोहयेदमारुन्धति यत्तेरिष्टं यत्ते दुत्तमस्ति पेष्ट्रं च आत्मनि धाता तद्भद्रया पुनः संदधत् परुषा परुः संते मज्जा मज्ञा भावतु समूते परुषा परुः संते मांसस्य विश्रस्थं समस्तपि रोहतु मज्जा मज्ञा संधीयता चर्मणा चर्म रोहतु असृप्ते अस्थिरोहतु मांसं मांसेन रोहतु लोमलोम्ना संकल्पयात् त्वचा संकल्पयात् त्वचम् असृप्ते अस्थिरोहतु छिन्नं सन्धेह्योषधे स उत्तिष्ठ प्रेहि प्रद्रावरथस्सु चक्रस्सु उपविश्वनाभिः प्रदिदिष्ठोर्ध्वः यदि कर्त्रं पादित्वा संसस्रे यदि वा स्मा प्रहृतो जघान ऋभुरथस्येवाङ्गानि सन्दधत्परुषा परुः। अथ अथर्ववेदस्य रोगनिवारणसूक्तम्। ओम उत देवा अबाहितं देवा उन्नायथा पुनः उतागश्च कृशं देवा देवा जीवयथा पुनः द्वाभिमौ वातौ वात आसिन्धोरापरावतः दक्ष्यं ते अन्य आवातव्या अन्यो वातु यद्रपः आवातबाहि भेषजं दिवातबाहि यद्रपः त्वं हि विश्ववेषज देवानां दूत ईयसे त्रायन्तामिमं देवाश्रायन्तां मरुता गणाः त्रायन्तां विश्वा भूतानि यथा यमरपा असत् आत्वागमं सन्तातिभिरथो अरिष्टतातिभिः दक्ष्यन्त उग्रमाभारिषं परायक्ष्मं सुवामिते अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजोऽयं शिवाभिमर्शनः हस्ताभ्यां दशशाखाभ्यां जिह्वा वाचः पुरोगवी अनामयित्नुभ्यां हस्ताभ्यां ताभ्यां त्वाभिमृशामसि। अथ अथर्ववेदस्य स्वर्ज्योतिःप्राप्तिसूक्तम्। ओम अजोह्य अग्नेरजनिष्ठशोकात्सो आपश्यज्जनिता रमग्रे तेन देवा देवतामग्र आयन्तेन रोहान् रुरुहित् मेध्यासः क्रमध्वमग्निना नागमुक्ष्यात् हस्तेषु बिभ्रातः दिवस्पृष्ठं स्वर्गत्वा मिश्रा देवेभिराध्वम् पृष्ठात् पृथिव्या अहमन्तरिक्ष्यामारूहमन्तरिक्ष्यात् दिवमारूहम् दिवो नागस्य पृष्ठा स्वर्ज्योतिर्ज्योतिरगामहम् दिवो नागस्य पृष्ठात् स्वर्ज्योतिरगामहम् स्वार्यन्तो नापेक्षन्त आद्याम्रो हन्ति रोदासि यज्ञं ये विश्वतो धारं सुविद्वां संविते निरे
अग्निप्रेहि प्रथमो देवता नाचक्षुर्देवानाभूतमानुषाणाम् यक्ष्यमाणा भृगो विश्वजोषा स्वर्यन्तु यजमान स्वस्ति अजमानज्मिमया साघृतेन दिव्यं सुपर्णं पायसं बृहन्तम् तेनागे स्म सुकृतस्य लोकं स्वरारोहन्तो अभिनाकामुत्तमम् पंचौदनं पंचभिरंगुलीभिर्द्रव्योद्धार पंचधेत्तमोदनं प्राच्यां दिशि शिरो अजस्य देहि दक्षिणायां दिशि दक्षिणं देहि पार्श्वम् प्रतीच्यां दिशि भसदामस्य देत्तारस्य दिशुत्तारं देहि पार्श्वम् ऊर्ध्वायां दिश्या अजस्यानुकं देहि दिशि ध्रुवायां देहि पाजस्यामन्तरिक्षे मध्यतो मध्यामस्य श्रुतमजं श्रुतया प्रोणोहि त्वचारङ्गैः ससंभृतं विश्वरूपं स उत्तिष्ठ्यतो अभिनाकामुत्तमं पद्भिश्चतुर्भिः प्रतितिष्ठदिक्षुः हरिः ओम्।